अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अंगन्यासोक्तमातरो बीजं नवार्णो मन्त्रशक्तिः दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशतीपाठाङ्गत्वेन जपे विनियोगः। ओं नमश्चण्डिकायै। मार्कण्डेयो वाच ओं यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रखण्डेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापतन्तस्य पश्यामि शोकदुःखभयं हि यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। ये त्वां स्मरन्ति देवेशी रक्षसे तान्न संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रियगजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषभाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्ङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानाम् अभयाय च धारयन्त्यायुधानीत्थं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहिमां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामैन्द्रे आग्नेय्यामग्निदेवता दक्षिणे पदवाराही नैरृत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पादकौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणी मे रक्षेदधस्ताद् वैष्णवी तथा एवं दश दिशो रक्षेच्चामुण्डा शववाहना जया मे जाग्रतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेदुमामूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवो रक्षेद् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिणी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौकालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षत कौमारी कण्ठदेशे तु चण्डिका घण्टिकाञ्चित्रघण्टा च महामाया च तालुके कामाक्षी चुबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकान्नलकूबरी स्कन्धयोः खड्गिनी रक्षेत् बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलेषु च नखाञ्छूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी मनःशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभोचकामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिकामेढ्रङ्गुदे महिषवाहिनी कट्यां भगवती रक्षेज्जानुनी विन्ध्यवासिनी जङ्घे महाबल रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंहे च पादपृष्ठे तु तैजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी नखान्तमुष्ट्राकराळी च केशांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामां सान्यस्थे मेधांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तञ्च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालामभेद्य सर्वसन्धिषु शुक्रं ब्रह्माणी मे रक्षेच्छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानो तथा व्यानमुदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षचण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेन्मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु
तत्सर्वं रक्ष मे देवी जगन्ते पापनाशिनी पदमेकं न गच्छेत् तुयतीच्छेज्जुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्धलाभश्च विजयः सार्वकामिकः यं चिन्तयते कामं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्यः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवीकला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेद्वर्षशतं साग्रमपमृत्यो विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरञ्जङ्गमञ्चैव कर्तृमञ्चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः सहजाकुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसभेतालाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राग्नस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते जगदम्बार्पणमस्तु। अस्य श्री अर्गला स्तोत्रमन्त्रस्य विष्णुरुषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता जगदम्बा प्रीत्यर्थे सप्तशतीपाठाङ्गत्वेन पाठे विनियोगः। ओं नमः चण्डिकायै। मार्कण्डेयो वाच ओं जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तुते। जगत्वन्देवि चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवि कालरात्रि नमोऽस्तुते। मधुकैटभविद्रावि विधातृवरदे नमः। रूपं देहि जगन्देहि ईशो देहि द्विषोजिः महिषासुरनिर्नाशि भक्तानां सुखदे नमः। रूपं देहि जगन्देहि ईशो देहि द्विषोजिः रक्तबीजवधे देवि चण्डमुण्डविनाशिनी रूपं देहि जगन्देहि ईशो देहि द्विषोजिः शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जगन्देहि ईशो देहि द्विषोजिः वन्दिताङ्घ्रियुगे देवि सर्वसौभाग्यदायिनी रूपं देहि जगन्देहि ईशो देहि द्विषोजिः अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जगन्देहि ईशो देहि द्विषोजिः नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जगन्देहि ईशो देहि द्विषोजिः स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जगन्देहि ईशो देहि द्विषोजिः चण्डिके सततं यत्त्वामर्चयन्तीह भक्तितः रूपं देहि जगन्देहि ईशो देहि द्विषोजिः देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जगन्देहि ईशो देहि द्विषोजिः विधेहि द्विषतान्नाशं विधेहि बलमुच्चकैः रूपं देहि जगन्देहि ईशो देहि द्विषोजिः विधेहि देवी कल्याणं विधेहि परमां श्रियं रूपं देहि जगन्देहि ईशो देहि द्विषोजिः सुरासुरशिरोरत्ननिघृष्टचरणेऽम्बिके रूपं देहि जगन्देहि ईशो देहि द्विषोजिः विद्यावन्दं यशस्वन्दं लक्ष्मीवन्दं जनं कुरु रूपं देहि जगन्देहि ईशो देहि द्विषोजिः प्रचण्डदैत्यदर्पघ्नचण्डिके प्रणताय मे रूपं देहि जगन्देहि ईशो देहि द्विषोजिः चतुर्भुजे चतुर्वक्त्रसंस्तुते परमेश्वरि रूपं देहि जगन्देहि ईशो देहि द्विषोजिः कृष्णेन संस्तुते देवि शाश्वतभक्त्या सदाम्बिके रूपं देहि जगन्देहि ईशो देहि द्विषोजिः हिमाचलसुतानाथ संस्तुते परमेश्वरि रूपं देहि जगन्देहि ईशो देहि द्विषोजिः इन्द्राणीपतिसद्भावपूजिते परमेश्वरि रूपं देहि जगन्देहि ईशो देहि द्विषोजिः देवि प्रचण्डदोर्दण्डदैत्यदर्पविनाशिनी रूपं देहि जगन्देहि ईशो देहि द्विषोजिः देवि भक्तजनोद्दामदत्तानन्दोदयेऽम्बिके रूपं देहि जगन्देहि ईशो देहि द्विषोजिः पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्ग संसारसागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा महास्तोत्रं पठेन्नरः स तु सप्तशती संख्यावरमाप्नोति सम्पदाम्। जगदम्बार्पणमस्तु। अस्य श्री कीलकमन्त्रस्य शिवऋषिः अनुष्टुप् छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थे सप्तशतीपाठाङ्गत्वेन पाठे विनियोगः। ओं नमश्चण्डिकायै। मार्कण्डेयो वाच ओं विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुपतां देवि स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कापि मां हरः कृत्वा निमन्त्रयामास सर्वमेव
तस्यैवमिदं शुभं स्तोत्रं वैचण्डिकायास्तु तच्च गुप्तं चकारसः समाप्तिर्न च पुण्यस्य तां यथा वन्ययन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः कुष्ठायां वा चतुर्दश्यामष्टं यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं योनिष्कीलां विधायैनां नित्यं जपति संस्फुटं ससिद्धस्य गणस्योऽपि गन्धर्वो जायते नरः न चैवाप्यटतस्तस्य भयं क्वापि इह जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परोमोक्षस्तूजिते सानकिञ्जनैः जगदम्बार्पणमस्तु। रात्रीति सूक्तस्य कुशिकसौभरो रात्रिर्वा भारद्वाजो ऋषिः रात्रिर्देवता गायत्री छन्दः रात्रिसूक्तपाठे विनियोगः। ओं नमश्चण्डिकायै ओं रात्रि व्यख्यदाजते पूरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्या निबतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरुस्वसा रमस्कृतोषसं देव्या आजति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेया मन्नविक्ष्महि वृक्षेण वा सतिं वयाः निग्रामा आसो अवीक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावया आवृक्या अमृकं यवयस्तेन मूर्म्ये अथा न सुतरा भव उपामापेपि शतमः कृष्णं व्यक्तमस्थिता उषारुणे वा यातया उपाते गा इवाकारं वृणीष्वदूहितर्दिवः रात्रिस्तो मन्न जिग्युषे जगदम्बार्पणमस्तु। अस्य श्री सप्तशती प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः आनन्दा शक्तिः रक्ततन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्री महाकाली प्रीत्यर्थे प्रथमचरित्रपाठे विनियोगः। ध्यानं खड्गञ्चक्रगदेषु चापवरिघान् शूलं भुजुण्डीं शिरः शङ्खं सन्दधतेङ्करैस्तृणयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तोत्स्वपिते हरो कमलजो हन्तुं मधुङ्कैटभम्। ओं नमश्चण्डिकायै ओं ऐं मार्कण्डेयो वाच सावर्णिसूर्यतनयो जो मनुः कथ्यतेष्टमः निशामयतदुत्पत्तिं विस्तराद् गततो मम महामाजानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचषेन्द्रे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूत्समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रान् वपुरुषान् बभूव श्रुत्रवभूपाः कोलाविध्वंसनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैर्पसतैर्युद्धे कोलाविध्वंसिभिर्जितः ततः स्वपुरमाजातो निजदेशाधिपो भवतु आक्रान्तस्य महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगजा व्याजेन हृतस्वाम्यस्य भूपतिः एकाकी हयमारुह्य जगामगहनं वनं स तत्राश्रमभद्राक्षे द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थो कञ्चित् सकालञ्च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे सोचिन्तयत् तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यतेन वा न जाने स प्रधानो मे शूरहस्ते सदा मदः मम वैरिवशं जातः कान् भोगानुपलप्स्यते एवमानुगता नित्यं प्रसादात् धनभोजनैः अनुवृत्तिं ध्रुवन्तेऽद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्विजशीलैस्तैः कुर्वद्भिः सततं ययं सञ्चितः सोऽतु दुःखेन क्षेङ्घोषो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं तदर्शसः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकरण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच सतं वैश्यः प्रशयावनृतो नृपं वैश्योवाच समाधन्नाम वैश्योऽहमुत्पन्नो धनिनाङ्कुले पुत्रदारैर्निरस्तस्य धनलोभादसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी नरस्तश्चाप्तबन्धुभिः सोऽहन्नवेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां च तसंस्थितः
किन्नु तेषां गृहे क्षेममक्षेमं किन्नु साम्प्रतं कथन्ते किन्नु सद्वृत्तान् दुर्वृत्ताः किन्नु मे सुताः। राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसं। वैश्योवाच एवमेव यथा प्राह भवानस्मद्गतं वचः किङ्करोऽपि न वर्ध्नातिमपरिष्ठुरतां मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं जहाति तेष्वेव मे मनः। किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यञ्च जायते करोमि किञ्यन्नमनस्तेष्वप्रीतिषु निष्ठुरं। मार्कण्डेय उवाच ततस्थो सहितो विप्रतं वनिं समुपस्थितौ समाधन्नापवैश्यो सौ स च पार्थिवसत्तमः कृत्वा तुतो यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथाः काश्चिच्चक्रतुर्वैश्यपार्थिवौ। राजोवाच भगवन्स्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय जन्मे मनसः स्वचित्ताय यत्तदां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाग्नस्य किमेतन्मुनिसत्तमा अयं जनिकतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दे तथाप्यति एवमेष तथा हञ्जद्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागजन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागजाति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं किन्तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानञ्च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथो भयोः। ज्ञानेऽपि सति पश्येतान् पतङ्गाञ्छावजञ्झुषु कणमोक्षादुर्तान् मोहात् पीड्यमानानपि क्षुधा मानुषामनजव्याघ्रः साभिलाषासु तान् प्रति लोभात् प्रत्युपकाराजन्वेतान् किं न पश्यसि तथापि मम तावर्ते मोहकर्ते निपातिताः महामायाप्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोहिते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्यमोहाय महामाया प्रगच्छति तया विसृज्यते विश्वं जगते तच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमामुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् का हि सा देवी महामायेति यं भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किन्द्विजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर। ऋषिरुवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यथा उत्पन्नेति तदालोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्ये कारणवे कृते आस्तिर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसरौ घोरौ ख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माण्डमुद्यतौ सनाभिकमले विष्णो स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तापसरोजोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रान्तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोर्तुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं ह्यपषट्कारस्वरात्मिका सुधात्ममक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या जारुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टो सृष्टरूपा त्वं स्थितिरूपा च पालने तथा संहृतरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतिस्पञ्च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापणी बाणभूषुण्डी परिघायुधा सौम्या सौम्यतराशेष सौम्येभ्यस्त्वतिसुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सतसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पात्यत्यो जगत् सोपनिद्रावशिन्नेतः कस्त्वां स्तोतुमहेश्वरः विष्णुशरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सात्वमित्थं प्रभावैः स्वैरुदारैर्देव संस्तुता मोहयितौ दुराधर्षावसरौ मधुकीटभौ प्रबोधञ्च जगत्स्वामी नियतामच्युतो लघु बोधश्चक्रितामस्य हन्तुमेतौ महासुरौ
ऋषिरुवाच एवं स्तुता तदादिपीतामसि तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहुहृदयेभ्यस्तथो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्निवेहिषेनात्ततः स ददृशे चितौ मधुकैटभौ दुरात्मानावतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पंचवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोस्मत्तौ व्रियतामिति केशवं श्रीभगवानुवाच भवेदामद्यमे तुष्टो मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापौमयं जगत् विलोक्येताभ्यं गतितो भगवान् कमलेक्षणः आवां जहिनयत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूजशृणुवदामि ते ऐं ॐ श्रीमार्कण्डेयपुराणे सावन्निके मंत्रे देवी महात्म्ये प्रथमः। अस्य श्री सप्तशती मध्यमचरित्रस्य विष्णुरुषिः महालक्ष्मीर्देवता उष्णिच्छन्दः शाकम्भरी शक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं महालक्ष्मी प्रीत्यर्थे मध्यमचरित्रपाठे विनियोगः। ध्यानम् अक्षस्रक्परशुगते शुकुलिशं पद्मं धनुः कुण्डिकां दण्डं शक्तिमसिञ्च जन्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नानुनां सेवे सैर्भमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ओं नमश्चण्डिकाजी। ओं ह्रीं ऋषिरुवाच देवासनमभूद्युद्धं पूर्णमब्धशतं पुरा महिषेऽसुराणामधिपे देवानाञ्च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून् महिषासुरः ततः प्राजिता देवाः पद्मजोनिं प्रजापतिम् पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तन्तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कथयामासुर्देवाभिभवविस्तरं सूर्येन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषाञ्चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वममरारिविचेष्टितं शरणं वः प्रपन्नास्मो वधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णश्च चक्रणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषाञ्चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसः कूटञ्ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजस्रपदेव शरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रियन्त्विषा यदभूच्छां भवन्तेजस्तेनाजायत तन्मुखं याम्येन च भवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं च इन्द्रेण च भवत् वारुणेन च जङ्घोरुनितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनाञ्जकराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयञ्जज्ञे तथा पापकतेजसा भ्रुवौ च सन्धियोस्तेजश्रवणावनिरस्य च अन्येषाञ्चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मदं प्रापुरमरा महिषार्दिताः शूलं शूलाद्विनिष्कृत्य ततो तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णसमुत्पाट्य स्वचक्रतः शङ्खं च वरुणशक्तिं ततो तस्यै हुताशनः मारुतो दत्तवां शापं बाणपूर्णे तथेषुधि वज्रमिन्द्रसमुत्पाट्य कुलुषादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामयिरावताद्गजात् कालदण्डाद्यमोदण्डं पाशञ्जाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुं समस्तरोमकूपेशरजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वग्रैवैकमुत्तमम् अङ्गुलीकरत्नानि समस्ताः स्वङ्गुलीषु च विश्वकर्मा ततो तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लानपङ्कजाम्बालां शिरस्युरसि चापराम् अदज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च
ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं दतो तस्य धत्तेजः पृथिवीमिमाम् अन्यैरपसुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः तस्या नादेन घोरेण कृत्स्नामा पूरितन्नभः अमाजताति महता प्रतिशब्दो महानुभूतु चक्षुभुः सुकलालोकाः समुद्राश्च चकम्परे चचालवसुधा चेलुस्सकलाश्च महीधराः जयेत देवाश्च मुदा तामोचुः सिंहवाहिनीं तुष्टुवरुमुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरुदायुधाः आह्क्यमेतदिति क्रोधादाभाष्य महिषासुरः अभ्यधावत तं शब्दमशेषे रुसरैर्वृतः सददर्शततो देवीं व्याप्तलोकत्रयं द्विषा यत्पादाक्रान्त्या नाथ भुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालं धनुर्जानिस्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रपवृते युद्धं दया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितकिन्तरं महिषासुरसेनानीश्चक्षुराज्ञो महासुरः युधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयिते षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नीतैरसलो महासुरः अयुतानां शते षड्भिर्बाष्कलो युधे रणे गजवाजिसहस्रौघैरणैकैः परिवारितः वृतोरथानां कोट्या च युद्धे तस्मिन्नयुध्यता बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागहयैर्वृताः युयुधुः संयुगे देव्याः सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयनां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्याः खड्गैः परशुपट्टिशैः केचिच्चित्कुपशक्तिः केचित्पाशांस्तथा परे देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रजिच्छेदनजशस्त्रास्त्रवर्षिणी अनायस्ताननादेवी स्तूयमाना सुरर्षिभिः ममोचासुरदेहेषु शस्त्राण्यस्त्राण्यस्परी सोऽपि क्रुद्धोद्धतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विवहुताशनः निःश्वासान्मुपचेयांश्च युध्यमानारणेऽम्बिका त एव सद्यः सम्भूता गणाश्शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहितान् अवादयन्तपठान् गणां शङ्खांस्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन कदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो न जघान महासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयतु केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोत्थितानि पातेन कदया भुविशेरते पेवश्च केचिद्रुधिरं मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराश्यरोघेण कृताः केचिद्रणाजरे श्येनानुकारिणः प्राणान् मौजुस्त्रदशार्दनाः केषांश्चिदबाहवश्छन्नाश्छन्नग्रीवास्तथा परे शिरांसि पेतरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुर्व्यां महातुराः एकबाह्वक्षचरणाः केचिद्देव्याद्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धा युयुधुर्देव्या गृहीतवर्मायुधाः नानुरुतश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्छन्नशिरसः खड्गशक्तिष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवीमन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्र भूत्संहारणः शोणितौघा महानद्य सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वारुणासुरवाजिनां क्षणेन तन्महासैन्यमुसुराणां तथाम्बिका निन्ये क्षयं यथा वह्निस्तृणदारुमहाचयं स च सिंहो महानादमुत्सृजन् धुतकेसरः शरीरेभ्यो मरारीणामसूनिव विजिन्वते देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैशान्ततुषुर्देवाः पुष्पवृष्टिमुचो दिवि श्रीमार्कण्डेयपुराणे सावर्णिके मनमन्दिरे देवी माहात्म्ये द्वितीयः। ओं नमश्चण्डिकायै ओं ह्रीं ऋषिर्वाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चक्षरक्षोपाद्ययो योद्धमथाम्बिकां सदेवीं सर्वर्षेण ववर्षसमरेसुरः यथा मेरुगिरे शृङ्गन्तोजपरशेणतो यतः तस्य चित्वा तु देवी लीलयैव शिरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्छेद च धनुस्सद्योध्वजं चातिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजसव्ये देवीमप्यति वेगवान् तस्या खड्गो भुजं प्राप्य पफालनृपनन्दना ततो जग्राहशूलं सुकोपादृणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः
जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदापतच्छूलं देवी छूलममुञ्चत तच्छूलं शतधातेन नीतुं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगामगजारूढश्चामरस्त्रदशार्दनः सोऽपि शक्तिं मोचाथ दिव्यास्तामम्बिकाद्रुतं हुङ्काराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरशूलं बाणैस्तदपि साच्छिनतु ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागन्महीं गतौ युधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव कराळश्च निपातितः देवी क्रुद्धागता पातैश्चूर्णयामास चोद्धतं बाष्कलं भिन्दिपालेन बाणैस्तां रन्तथान्धकम् उग्रास्यमुग्रवीर्यञ्च तथैव च महाहनुं त्रिनेत्राचित्रशूलेन जघान परमेश्वरी बिडालस्यासनाकाजात् पातयामास वैशिरः दोद्धरं दुर्मुखं जोभो शिरेर्निन्येयमक्षयम् एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चिदुन्नप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलिताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानेकमभ्यधावतसोऽसुरः सिंहं हन्तुं महादेव्याः कोपञ्चक्रे तदोऽम्बिका सोऽपि कोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चांश्चिक्षेप च ननाद च वेगभ्रमणविक्षुन्नामहीतस्य व्यशीर्यता लाङ्गूलेन हतश्चाब्धिः प्लावयामास सर्वतः धृतशृङ्गविभिन्नाश्च खण्डं खण्डं युयुर्घनाः श्वासानलास्ताः शतसो निपेतन्नभसोचलाः इति क्रोधसमात्मातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदा करोतु साक्षिप्त्वा तस्य वैपाशन्तं बबन्ध महासुरं तत्याजमाहिषन् रूपं सोऽपिबद्धो महामृधे ततः सिंहो भवत्सद्यो यावत् तस्याम्बिका शिरः छिनत्य तावत् पुरुषः खड्गपाणेरादृश्यत तद एवाशु पुरुषं देवी च छेदसायकैः तं खड्गचर्मणा साद्धं ततः सोऽभून्महागजः करेण च महासिंहं च करशजगज्ज च करशदस्तकरं देवी खड्गेन निरकृन्तत ततो महासुरो भोजो माहेशं बभ्रास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमं पपौ पुनः पुनश्चैव चहासा रुणलोचना ननर्दचासरस्वोऽपि वरवीर्यमदोद्धतः विषाणाभ्यां च जिक्षेपचण्डिकां प्रतिभूधरान् सा च तान् बृहतांस्तेन चूर्णयन्ती श्रोत्करैः उवाच तं मधोद्भूतमुखारागकुलाक्षरं देव्यवाच गर्जगर्जक्षणं मूढमधु यावत् पिबाम्यहं मया त्वयिहते यत्रैव गर्जश्यन्त्याशु देवताः ऋषिर्वाच एवमुक्त्वा समुत्पत्य सारूढः तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनवताडयत् ततः स्वपिपदाक्रान्तस्तजान्य च मुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासना देव्या शिरश्छित्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यन्ननाशदत् प्रहर्षञ्च परञ्जग्मुः सकला देवतागणाः तुष्टुपुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुरुगन्धर्वपतयो नान्दोतोश्चाप्सरो गणाः श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये तृतीयः। ओं ह्रीं ऋषिर्वाच शक्रादगे सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मने सुरारिबले च देव्या तां तुष्टुवुः प्राणातीनं शिरोधरां सा वाग्भिः प्रहर्षपलकोद्गमचारुदेहाः देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नताः स्म विदधातु शुभानिसानः यस्याः प्रभावमतुलं भगवानन्दो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय च शुभभयश्च मतिं करोतु या श्री स्वयं सुकृतिनां भुवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तान् त्वामृता स्म परिपालय देवी विश्वं किं वर्णयाम तव रूपमचिन्त्यमेतत् किञ्चादिवीर्यमसुरक्षैकारि भूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्या सुरदेवगणादिकेषु हेतुसमस्तजगतान्त्रिगणापदोषैर्नग्नायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वाहा वै पितृगणस्य च तृप्तिः तुरुच्चार्यसे त्वमत एव जनैः सुधा च या मुक्तिहेतुरविदिं च महाव्रतात्ममभ्यस्यसे सुनियतीन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सविमलर्जजुषान्धानमुद्गीतरम्यपदपाटवताञ्च साम्नां देवी त्रये भगवते भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री
मेधासि देवी विद्याकलशास्त्रसारा दुर्गा सुदुर्गभवसागरनौरसङ्गा श्रीः कैटभारिहृदयैककृताधिभासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्रबिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटीकराळमुद्यच्छशाङ्क सदृशच्छवियन्न सद्यः प्राणान् मुमोच महिषस्तदतेव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशये कोपवती कुलानि विज्ञातमे तदधुनैव यतस्तमेतन्नेतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीतति धर्मवर्गः धन्यास्त एव निभृतात्मजभृत्युदारा येषां सदाभ्युदयदा भवती प्रसन्ना धर्म्याणि देव सकलानि सदैव कर्माणि यत्यादृतः प्रतिदिनं सुकृते करोति स्वर्गं प्रयाति च ततो भवती प्रसादात् लोकत्रयेऽपि फलदा ननु देवतेन दुर्गे स्मृता हरसि भीतमशेषजन्तोः स्वस्थैः स्मृता मतिमदेव शुभां ददासि दारिद्र्यदुःखभयहारिणिकात्मधन्या सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगतुपैति सुखं तथैते कुर्वन्तो नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तमत्वेति नो न महितान् विरिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरा नरिषु यत्पहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता युद्धं मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रभाणिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्ति निवहेन दृशोऽसुराणां यन्नागतावलयमंशुमदिन्दुखण्डयोग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवशीलं रूपं तथैतदविजिञ्जमतुल्यमन्यैः वीर्यञ्च हन्तृहृतदेवपराक्रमाणां वैरिष्वपि प्रकटतैव दयात्वयेत्थं केनोपमा भवतु तेस्य पराक्रमस्य रूपञ्च भयकार्य तिहारिकुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवन् रिपुगुणा भयमप्यपास्तमस्माकमुन्मदसुरारिभवन्नमस्ते शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्या निस्वनेन च प्राच्यां रक्षप्रतीच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य पुत्रस्यान्तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चान्त्यन्तघोराणि तैरक्षास्मांस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रदशैर्दिव्यैर्धूपैस्तु धूपिता प्राहप्रसादसुमुखे समस्तान् प्रणतान् सुरान् देव्यवाच प्रियतान् त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयन्निहतः शत्रुरस्माकं महिषासुरः यदि चापि विरोधयस्त्वयास्माकं महेश्वरी संस्मृतात्मन्नो हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने तस्य वित्तर्धि विभवैर्धनदारादिसम्पदां वर्धये अस्मत्प्रसन्नात्मं भवेथा सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोर्धे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृपा इत्येतत्कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवतु तथायि दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते हरिं ओं श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये चतुर्थः। अस्य श्री सप्तशत्युत्तमचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप्छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं श्रीमहासरस्वती प्रीत्यर्थे उत्तमचरितपाठे विनियोगः। घण्टाशूलहलानि शङ्खमसुरे चक्रं धनुस्साजकं हस्ताब्जैर्दधतीं घनान्तबलसच्छीतां सुतुल्यप्रभां गौरीदेहसमुद्भवान्द्रजगतामाधारभूतां महा पूर्वामत्र सरस्वती मनुभजे शुम्भादिदैत्यार्दिनीम्। ओं नमश्चण्डिकायै ओं क्लीं ऋषिर्वाच पुराशुम्भनिशुम्भाभ्यां सुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागास्य हृतामदबलाश्रयात् तावेव सूर्यतान्तद्वदधिकारं तथैन्दवं कौबेरमथयाम्यञ्च चक्रादे वृणस्य च तावेव पवनर्धञ्च चक्रतुर्वह्निकर्म च ततो देवाविनर्धोता भ्रष्टराज्याः पराजिताः कृताधिकारास्तदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां
यस्माकं वरदत्तो यथापच स्मृताखिलाः भवता अन्नासयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देव हिमवन्तन्नगेश्वरं जग्मस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुभुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मृतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्रूपण्यै सुखायै सततं नमः कल्याण्ये प्रणतां वृद्ध्यै सिद्ध्यै कूर्मो नमो नमः नैरृत्यै बुभृतां लक्ष्मी शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायै शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्रे भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चित्रूपेण या कृष्णमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुता सुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेशसेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः यासां प्रतञ्चोद्ध तदैत्यतापितेरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापतो भक्ति विनम्रमूर्तिभिः ऋषिर्वाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययोतो ये जाह्नव्या नृपनन्दना साब्रवीत्तान् सुरान् शुभ्रुर्भवद्भिस्तूयितेऽत्र शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा स्तोत्रं ममैतत्कृते शुम्भतेति निराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या निसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनर्गतायान्तकृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकाम्बरं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डस्य भृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीवसमनोहरा काप्यास्ते श्रीमहाराजभासयन्ती हिमाचलं नैव तादृक्कुजद्रूपं दृष्टिं केन चिदुत्तमं नाजिताङ्काप्यसो देवी गृह्यतां च सुरेश्वरा स्त्रीरत्नमतिचारवङ्गे द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्रदां भवान् द्रष्टुमर्हति यानि रत्नानि मणियोगजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्विते गृहे ऐरावतः समानीतो गजरत्नं पुरन्द्रात् पारिजातधरुश्चायं तथैवोच्चे श्रवाहयः विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतं निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीन्दतो चाब्धिर्मालामम्लानपङ्कजां छत्रं ते वारुणङ्गेः काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरोजः पुरासीत् प्रजापतेः मृत्योर्क्रान्तदानामशक्तिरीशत्वया हृता पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्य
प्रजाभ्यजाताश्च समस्ता रत्नजातयः वह्निरपि ददोतुभ्यमग्नि शौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिर्वाच निशम्येतपचशुम्भः सतता चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेत् च वक्तव्या सागत्वा वचनान् मम यथा चाभ्येदसम्प्रीत्या तथा कारयन्त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशे तु शोभने सा देवी तां ततः पुराः श्लक्ष्णं मधुरया गिरा दूतोवाच देवी दैत्येश्वरशुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिह गतः अव्याहताग्नः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यारिः स यदाः शृणुष्व ततो मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम पश्यान्यशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं क्षीरोदमधनोद्भूतमश्वरत्नं ममामरैः उच्चैश्रवससौक्नं तत्प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतान् त्वां देवी लोके मन्यामहे मयं सा त्वमस्मानुपागच्छयतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमृविक्रमं भजत्वञ्जञ्जलापाङ्गे रत्नभूतासि वै यतः परमैश्वर्यमदलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिर्वाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्राजये तन्धार्यते जगतु देव्यवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् प्रियोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किन्त्वत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वा प्रतिज्ञा जागृता पुरा योमाञ्जयति सङ्ग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तथा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः माञ्जित्वा किञ्चरेणात्र पाणिं गृह्णात मे लघु दूतोवाच अवलिप्ता समैवं तं देवी ब्रूहिमाग्रतः त्रैलोक्ये कः पुमांस्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानवयुधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्रीत्वमेकिका इन्द्राद्याः सकला देवास्तस्थुर्येषान्न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि सम्मुखं सात्वं गच्छमयैवोक्ता पार्श्वं शुम्भरिशुम्भयोः केशाकर्षणनिर्धूतगौरवामागमिष्यसि देव्यवाच एवमेतद्बलिशुम्भो निशुम्भस्यादिवीर्यवान् किं करोमि प्रतिज्ञामि यदनालोचिता पुरा सत्वं गच्छमयोक्तं ते यदे तत्सर्वमादृतः तथा चक्ष्वासुरेन्द्राय स च योक्तं करोतु ततु श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये पञ्चमः नमश्चण्डिकायै ओं क्लीं ऋषिर्वाच इत्याकर्ण्यवचो देव्या सदूतो मर्षपूरितः समाचिष्टसमागम्य दैत्यराजाजविस्तरात् तस्य दूतस्य तद्वागमाकर्ण्या सुरराट् ततः सक्रोधप्राह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशुत्वं स्वसैन्यपरिवारितः तामानयबलादुष्टाङ्केशाकरशनविह्वलां तत्परित्राणदः कश्चित् यदि वोत्तिष्ठते पुरः सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिर्वाच तेनाज्ञप्तस्ततः शीघ्रं सदैत्यो धूम्रलोचनः मृतषष्ट्या सहस्राणामसुराणां द्रुतं यजौ सुदृष्ट्वा तां ततो देवीं तु हिनाचलसंस्थितां जगादोच्चैः प्रजाहितमूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयं येषकेशाकरशनविह्वलां देव्यवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नैः समावेन् ततः किं ते करोम्यहं ऋषिर्वाच इत्युक्तस्वभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारणेव तं भस्मसाच्चकाराम्बिका ततः अधकृतं महासैन्यमुसराणां तथाम्बिका ववर्षसायिकैस्तीक्ष्णैस्तथा शक्तिपरश्वथैः ततो धतषडः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनाजां सिंहो देव्या स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् सजघान् महासुरान् केषांश्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपोचरुधरं कोष्ठान्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयन्नीतं महात्मना तेन केसरिणा देव्या वाहनेन अतिकोपिना श्रुत्वा तमसरं देव्या निहन्तं धूम्रलोचनं बलं च क्षयितं कृत्स्नं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास चतौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छद् गत्वा तसा समानीता लघु केशेष्वाकृष्य बद्भावा यदिव संशयो युधि तथा सैषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकां श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्य षष्ठः ओं नमश्चण्डिकायै ओं क्लीं ऋषिर्वाच
आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता यजुरभ्युद्यथायुधाः तदृशुस्ते ततो देवीमी शुद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रोरुद्यताः आकृष्णचापासिधरास्तथान्ये तत्समीपकाः ततः कोपञ्चकारोच्चेनम्बिका तानरीन् प्रति कोपेन चास्या वदनं मशीवर्णमभूत्तदा भ्रुकुटीकुटिलात्तस्य ललाटफलकादृतं काळीकराळवदना विनिष्क्रान्तासिपासिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपचर्मपरिधाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलं पार्ष्णिग्राहाङ्कुशग्राहयोधघण्टा समन्वितान् समादायैकहस्तेन मुखे च क्षेपवारणान् तथैपयोधन् तुरगे रथं सारथिना सह निक्षिप्तवक्त्रे दशनैश्चर्वयन्त्यति भैरवम् एकञ्जग्राह केशे शिग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमृसान्यमुपोथयतु तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राह हरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वम् असुराणां दुरात्मनां ममर्दा भक्षयंश्चान्यान्यांश्चात्ताडयत्तथा असिना निहताः केचित् खड्वाङ्गताडिताः जिग्मरुविनाशमसुरादन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वम् असुराणां निपातितं दृष्ट्वा चण्डोऽभिदुद्रापताङ्काळीमतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीं महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विशमानानि तन्मुखं बभुर्यथार्कबिम्बानि सुबुहो निघनोदरं ततो जहासादृशा भीमं भैरवनादिनी काळीकराळवक्त्रान्तदुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावता गृहीत्वा चास्य केशेषु शिरस्तिनासिनाच्छनतु अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डन्निपातितं तमप्यपाति यद्भूमौ सा खड्गाभिहतं वृषा हतशेषन्त तस्सैन्यं दृष्ट्वा चण्डन्निपातितं मुण्डञ्च सुमहावीर्यं दिशो भैजे भयातुरं शिरश्चण्डस्य काळी च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्ठा समिश्रमभ्येति चण्डिकां मया तवात्रोपहृतौ चण्डमुण्डौ महापशौ युद्धयज्ञे स्वयं शुम्भन् निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच काळीं कल्याणी ललितीं चण्डिकां वचः यस्माच्चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि। श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सप्तमः। ओं नमश्चण्डिकायै। ओं क्लीं ऋषिरुवाच चण्डे च नहृदे दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षैतेष्वशरेश्वरः ततः कोपपराधे चेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां च तुरुषीतिर्निर्यान्तस्वबलैर्वृताः कोटिवीर्याट् पञ्चाशदसुराणाङ्कुलानि वै शतङ्कुलानि धौम्राणान् निर्गच्छन्तु ममाज्ञया कालकादौर्हृदामौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्य सुरपतिशुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यप्रतिभीषणं ज्यास्वनैः पूरयामास धरणे गगनान्तरं ततः सिंहो महानाथमतीव कृतवान् नृपा घण्टास्वने तन्नाथमम्बिका चोपबृंहयत् धनुर्ज्या सिंहघण्टानां नादापूरितदिग्मुखा निनादैर्भैष्णैः काळी जिज्ञा विस्तारितानना तन्निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशं देवै सिंहस्तदा काले सर्वशैः परिवारिताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषां भवाजामनसिंहानामतिवीर्यबलान्विताः ब्रह्मेशुकः विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाजयौ हंसयुक्तिवमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणशक्तिर्ब्रह्मणि साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी सिक्तहस्ता च मयूरपरवाहना योद्धुमभ्यायुजो दैत्यानम्बिका गृहरूपिणी तथैव वैष्णवीशक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्ग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतनुरूपं या बिभ्रतो हरेः शक्तिस्साप्यायजो तत्र वाराहीं बिभ्रती तनुं नारसिंहेन्द्रसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवेन्द्रियगजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशानो देवशक्तिभिः
हन्यन्तामसुरा शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरात् विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिलमीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भन्निशुम्भं च दानवावतिगर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रियातपातालं यदि जीवितुमिच्छथ बलावलेपादथ चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छतु दुर्प्यन्तमच्छिवाः पिशितेन वः यतो नियुक्तो दौत्यतया देव्या शिवस्वयं शिवदूतेति लोकेऽस्मिन् ततः सा ख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः शर्वाख्यातं महासुराः अमरशापूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशेक्त्युष्टिवृष्टिभिः ववृषुरुद्धतामर्षास्तान् देवीममरारयः सा च तान् प्रहितान् बाणान् छोलशक्तिपरस्फुधान् चिच्छेतलीलयात्मा तद्धनुर्मुक्तैर्महेषुभिः तस्याग्रतस्तथा काळीशूलपादविदारितान् खट्वाङ्गपोथितांश्चारीन् कुर्वती व्यचरत्तदा कमण्डलजलाक्षेपहतवीर्यान् हतोजसः ब्रह्माणे जाग्रोच्छत्रोणु येन येन स्पधावती माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघानकौमारी तथा शक्त्यादिकौपिना ऐन्द्रियकुलशपातेन शतशो दैत्यदानवाः पेतृविदारताः पृथ्व्यां रुधिरोगप्रवर्षिणः तुण्डप्रहारबुद्ध्वस्ता दंष्ट्राग्रक्षतपक्षतः वाराहमूर्त्यान्यपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंहे च चाराजो नादापूर्णदिगम्बरा चण्डाट्टहासेरसुराः शिवदूत्यभिदूषिताः वेदः पृथिव्यां पतितांस्तांश्च खादाथ सा तदा इति मातृगणं क्रुद्धं मर्दयन्तन् महासुरान् दृष्ट्वाभ्युपाजैर्विविधर्नेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धमभ्याजयो क्रुद्धोरक्तबीजो महासुरः रक्तबिन्दर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतितिमेदिन्यान् तत्प्रमाणस्तदासुरः युधे सकदा पाण्डेरिन्द्रशक्त्या महासुरः ततश्चेन्द्रियस्ववज्रेण रक्तबीजमताडयतु कुलशेन तस्याशु बहुषु श्रावशोणितं समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद् रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चाप्यैधस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरोजिता विवाहरक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवे समरे चेनञ्चक्रेण भिजघानः कथयाताडयामास ऐन्द्रियतमसुरेश्वरं वैष्णवे चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघानकौमारी वाराही च तथाशिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापगतयादैत्य सर्वा एवाहनत्पृथक् मातरोः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि अपादयोभिः रक्तोऽगस्तिना सञ्छतसोऽसुराः तैश्चासुरा सृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवाभयमाजग्मुरुत्तमं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्पुरा उवाच काळीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेण नेनवेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयन् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया जोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तान् ततो देवी शूलेनाभिजघानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वा जघानाथ गदया तत्र चण्डिकां न चास्यावेदना अञ्जक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहात् बहुषु श्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता यस्य रक्तपातान् महासुराः तांश्च खादाथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरुषभिरुष्टिभिः जघानरक्तबीजं दञ्जामुण्डा पीतुशोणितं सपपातमहे पृष्ठे शस्त्रसङ्घसमाहतः निरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतलमम्बावस्तुषान् रूपा तेषां मातृगणो जातो ननर्तास्त्रुङ्मदोद्धतः श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये अष्टमः। ओं नमश्चण्डिकाजी ओं क्लीं राजोवाच विचित्रपदमाख्यातं भगवन् भवता मम हेव्याश्चरतमाहात्म्यं रक्तबीजपदाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातते चकारजम्भो इत्कर्मनिशुम्भश्चातिकोपनः विसुरुवाच चकारकोपमतुलो रक्तबीजे निपातते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन् शुम्भोत मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टोऽष्टपुटाः क्रुद्धा हन्तुं देवीमुपाययुः
आजगाम महावीर्य शुंभोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपां कृत्वा युद्धन्तु मातृभिः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोघ्रं मेघयोरिपवर्षतोः चिच्छेदास्तांश्चरांस्ताभ्यां चण्डिका स्मुशरोत्करैः ताडयामाश जाङ्गेषु शस्त्रौघैरशरेश्पुरौ निशुम्भो निशतं खड्गं चर्मचादायिसुप्रभम् अताडयन्मूर्ध्वसिंहं देव्या वाहनमुत्तमं ताडिदेवाहने देवी क्षुरप्रेणासमुत्तमं निशुम्भस्यासु चिच्छेदचर्मजाप्यष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं जिक्षेपसोऽसुरः तामप्यस्य द्विधाचक्रे चक्रेडाभिमुखागतां कोपात्मातो निशुम्भोऽथ शूलञ्जग्राहदानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयतु आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तन्तमायन्तं दैत्यपुङ्गवम् आहत्य देवी बाणोघैरपातीत भूतले तस्मिन् निपतते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतेव संक्रुद्धः प्रजजो हन्तिमम्बिकां सरथस्थस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभ्रतलैर्व्याप्त्या बभूनभः तमायन्तं समालोक्य देवी शङ्खमवादयतु ज्या शब्दं चापि धनुषश्चकारातेव दुस्सहं पूरयामास कगभोनजघण्टा सुनेन च समस्तदैत्यसैन्यानां तेजोपधविधायिना ततः सिंहो महानादैस्त्याजितेभ महामदैः पूरयामास गगनं गान्तथैव दिशो दिशा ततः काली समुत्पत्य गगनं क्ष्ममताडयितो कराभ्यन्तर्निनादेन प्राक्स्वनास्ते तिरोहिताः हट्टाट्टहासमशिवं शिवदूती चकारः तैः शब्दे रसरास्तेषु शुम्भः कोपं प्रञ्ययौ दुरात्मंस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः शुम्भेनागत्या चिक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निगुडाभासारिणस्तामहुल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनिस्वनो घोरो युधवान् विनीपते शुम्भमुक्तान् छरान् देवीन् शुम्भस्तत्प्रहितान् छरान् चिच्छेदश्पशुरैरुग्रैश्यतशोथसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतं सतताभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघानशरैर्देवीं काळीं केसरीं तथा पुनश्च कृत्वा बाहूनामैदं धनुजेश्वरः चक्रायुधेन दितिजश्छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वसरैः सायकांश्चितान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वैहन्तं दैत्यसेना समावृतः तस्यापतते एवाशु गदाञ्चिच्छेदचण्डिका खड्गेन शितधारेण सचशूलं समादते शूलहस्तं समायान्तन्निशुम्भमपरार्दनं हृदिविव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान् निस्मृतोपुरः महाबलो महावीर्यस्तिष्ठेति पुरुषोपतन् तस्य निष्क्रामतो देवी प्रहस्य स्वरवत्ततः शिरश्चिच्छेदखड्गेन ततो सा वपतद्भवि ततः सिंहस्य घातोग्नं दंष्ट्राक्षन् शिरोधरान् असुरांस्तांस्तथा काली शिवदूती तथा पुरान् कौमारीशक्तिनिर्भिन्नाः केचन्ने शर्महासुराः ब्रह्माणि मन्त्रभूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराहीतुण्डघातिने केचिचूर्णे कृता भवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाः कृताः वज्रेण चेन्द्रियहस्ताग्रविमुक्तेन तथा परे केचिद्विनेषुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्च परे काले शिवदूती मृगाधिपैः श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये नवमः ओं ऋषिर्वाच निशुम्भन्निहतं दृष्ट्वा भ्रातरं प्राणसंहितं हन्यमानं बलं चैव शुम्भक्रुद्धो ब्रवीद्वचः बलाबले पाद्दुष्टे त्वं मा दुर्गे गर्वमापः अन्यासां बलमाश्रित्य युध्यसे यातिमानिनि देव्यवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्येतादुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्तादेव्यो ब्रह्माणि प्रमुखालयं तस्या देव्या स्तनो जग्मुरेकैवासीत् तदाम्बिका देव्यवाच अहं विभूत्या बाहुभैर्यरूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठां याजौ स्थिरो भव ऋषिर्वाच ततः प्रववृत युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणं शरवर्षैश्यते शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूत् भूयः सर्वलोकभयङ्करं दिव्यान्यास्त्राणि शतशो मम च यान्यधाम्बिका बभञ्जतानि दैत्येन्द्रस्तत्प्रते घातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ततः शरशदैर्देवी माच्छादयति सोऽसुरः सापि तत्कविता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुष दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेदि देवी चक्रेण तामप्यशिखरे स्थितां ततः खड्गमुपादाय शतचन्द्रं च भानुवत् अभ्यधावत्तदा देवीं दैत्यानामधिवेश्वरः तस्यापतदे एवाशु खड्गं चिच्छेदचण्डिका धरणमुक्तेश्चर्बाणैश्चर्मचार्ककरामलं हताश्वः स तदा दैत्यश्चन धन्वा विसारथिः
जग्राहमुद्गरं घोरम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरन् निशितैश्वरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तञ्चापि सा देवी तलेनो रस्यताडयितो तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्त्य च प्रगृह्योचेन् देवीं गगनमास्थितः तत्रापि सा निराधारा युधे तेन चण्डिका नेद्धङ्के ददातीत्यश्चण्डिका च परस्परं चक्रुतुः प्रथमं सिद्धमुनिविस्मयकारकं ततो नियुद्धं सुरं कृत्वा तेनाम्बिका सह उत्पाट्य भ्रामयामास चक्षीबधरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायन्तं ततो दिवि सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सकतासुः पपातोर्व्यां देवी शूलाग्रवीक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मने जगत्स्वास्थ्यमतीवापनिर्मलं च भवन्नभः उत्पातमेघाः स्वल्काये प्रागाः संस्थे शमय्ययुः सरितोमार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवर्निहते तस्मिन् गन्धर्वा ललितं जगुः अवादयंस्तथैवान्येन ऋतुश्चाप्सरो गणाः बभुः पुण्यास्तदा वातस्य प्रभुभूद्दिवाकरः जज्वलश्चाग्नयः शान्ताः शान्तादिग्जनितस्वनाः जगदम्बा श्रीमार्कण्डेयपुराणे सावर्णिके देवी माहात्म्ये दशमः। ओं ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रे सेन्द्रासुरावन्यपुरोगमास्तां कात्यायनीं दुष्टवृष्लाभाद्विकाशवक्त्राब्धिविकाशताशाः देवी प्रपन्नार्थहरे प्रसीद प्रसीद मात्र जगदोऽखिलस्य प्रसीद विश्वेश्वरी पाहि विश्वं त्वमेश्वरी देवचराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयेतदाप्यायते कृत्समलङ्घवीर्ये त्वं वैष्णवी शक्तिनन्दवीर्या विश्वस्य बीजं परमासमाज सम्मोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्यासमस्तास्तव देवीभेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूर्वतमं वै एतत् काते स्तुतिस्तव्य परापरोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुतयैका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गते देवी नारायणे नमोस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतो शक्ते नारायणे नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणे नमोस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणे नमोस्तुते शरणागतदीनार्थपरित्राणपरायणे सर्वस्यार्थहरे देवी नारायणे नमोस्तुते हंसयुक्तिमानस्थे ब्रह्मणे रूपधारिणि कौशाम्भः अक्षरिके देवी नारायणे नमोस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनि माहेश्वरी स्वरूपेण नारायणे नमोस्तुते मयूरकुक्कुटव्रते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणे नमोस्तुते शङ्खचक्रगदाशार्ङ्गगृहीतपरमायुधे प्रसीद वैष्णवीरूपे नारायणे नमोस्तुते गृहीतोग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्धरे वराहरूपिणि शिवे नारायणे नमोस्तुते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणे नमोस्तुते किरीटिनमहावज्रसहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रिये नारायणे नमोस्तुते शिवदूतीस्वरूपेण हतदैत्य महाबले घोररूपे महारावे नारायणे नमोस्तुते दंष्ट्राकराळवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणे नमोस्तुते लक्ष्मी अज्जे महाविद्ये श्रद्धे पुष्टे स्पृधे ध्रुवे महारात्रि महाविद्ये नारायणे नमोस्तुते मेधे सरस्वतिवरे भूतिभाभ्रवतांसि नीते त्वं प्रसीदीशे नारायणे नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवि दुर्गे देवी नमोस्तुते एतत्तेवदनं सौम्यं लोचनत्रयभूषितं पातुनः सर्वभीतिभ्यः कात्यायने नमोस्तुते ज्वालाकराणमत्युग्रमशेषासुरसूदनं त्रिशूलं पातुनो भीतेर्भद्रकाळि नमोस्तुते हीनस्थितैत्यदेजां शिस्वनेन पूर्यजा जगतो साघण्टापतनो देवी पापेभ्यो नुस्तानि वा आसुरा सृग्वसापङ्गचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयं रोगानशेषानपंसु दुष्टारुष्टादगामान् सकलानभीष्टान् त्वामाश्रितानां न विनराणां त्वामाश्रिता ह्याश्रयितां प्रयान्ति एतत्कुर्तुं यत्कदनं त्वयाद्य धर्मद्विषां देवी महासुराणां रूपैरणेकैर्बहुधात्ममूर्तिं कृत्वाम्बिकेत् प्रकरोदकान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु जगात्वदन्या ममत्वकर्तेति महान्धकारे विभ्रामयत्येतदेव विश्वं रक्षांसि यत्रोग्रविशास्नागा यत्रारयो दस्युबलानि यत्र दावाननो यत्र तथाभ्यमध्ये तत्र स्थितात्मं परिभास विश्वं विश्वेश्वरी त्वं परिभास विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवते भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः देवी प्रसीद परिपालयनोर्भीते नित्यं यथा सर्वथा तथनैव सद्यः
पापानि सर्वजगतां प्रशमं नयाशूत्पातभागजनितां च महोपसर्गान् प्रणतानां प्रसीदत्वं देवी विश्वार्थहारिणी त्रैलोक्यवासनमिड्येव लोकानां वरदा भव देव्यवाच वरदाहं सुरगणां वरं यन्मनसेत्यथ तं वृणध्वं प्रगच्छामि जगतामुपकारकं देवा ऊचुः सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरविनाशनं देव्यवाच वैवस्वतेन्द्रे प्राप्ते 28मे युगे शुम्भो निशुम्भश्चैवान्या उत्पत्स्यते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तो नासिगिष्यामि विन्ध्याचलनिवासिनी पुनरप्यद्रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रजित्तां सुदानवान् भक्ष्यन्त्यां स्थितानुग्रान् वैप्रजित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाटिमे कुसुमपमाः ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां भूयश्च शतवार्षिक्यमनावृष्ट्यामनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययो निजा ततश्चितेर्नेत्राणां निरीक्षिष्यामि यन्मुनीं कीर्तयिष्यञ्जपनजाश्रिताक्षेमिति मां ततोऽहमखिलं लोकमात्मदेहसमुद्भवैः भरिष्यामि सुराशाकैरावृष्टैः प्राणधारकैः शाकम्भरीति विख्यातं तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमन् रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनिगे सर्वे स्तोष्यन्त्या नमनमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्घे षट्पदं त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरं भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदा अवतर्याहं करिष्याम्यरिसंशयम् श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये 11 ॐ देव्यवाच एभिस्तवैश्च मान्नित्यं स्तोष्येते यः समाहितः तस्याहं सकलां बाधां नाशयिष्याम्यसंशयं मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वधं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानचापतः भविष्यति न दारिद्र्यं न च वेष्टवियोजनं शत्रुतो न भयं तस्य दस्युतो वानराजतः न शस्त्रानलतो योगात् कदाचित् सम्भविष्यति तस्मान् मम इदं माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत् उपसर्गान् शेषामस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पादं माहात्म्यं शमयेन् मम यत्र एतत् पाठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यं सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं मम एतच्चरितमुच्चार्यं श्राव्यमेव च जानता वापि बलिपूजा तथा कृतां प्रतीच्छिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिके तस्यां मम एतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति संशयः श्रुत्वा मम एतन्माहात्म्यं तथा चोत्पत्तिके शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान् कृपवः संशये यान्ति कल्याणं चोपपद्यते नन्दते च कुलुम्बं सां माहात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गाः शमय्यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च दुर्भिर्दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमं दुरूर्तानां शेषानां बलहालङ्करं परं रक्षोभूतपिशाचानां पठनादेवनाशनं सर्वं मम एतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणं भोजनैर्होमैः प्रोक्षणैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतर्मे कृते सास्मिन् सकृत्सु जरते श्रुते श्रुतुं हरति पापानि तथारोग्यं प्रगच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरकृतं भयं सा न जायते युष्माभिस्ततयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्त्वास्तु प्रगच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वावदावाग्निपरिवारितः तस्युभिर्वावृतशून्यो गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुजातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा
आघूर्णितो बाबातेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु संग्रामे पशुधारिणे सर्वाबाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममैतच्चरितन्नरो चेतसङ्कटात् मम प्रभावात् सिंहाद्यातस्य वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिर्वाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैव अन्तर्धीयत तेऽपि देवा निरातङ्का स्वाधिकारान् यथा पुरा यज्ञभागभुज सर्वे चक्रोर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसुनि तस्मिन् महोग्र तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूपजगतः परिपालनं तये तन्मोह्यते विश्वं सैव विश्वं प्रसूजिते सायाचिता च विज्ञानतुष्टा रुद्धिं प्रयच्छति व्याप्तं तयेतत्सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया शैवकाले महामारी शैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां शैवकाले सनातने भवकाले नृणां शैव लक्ष्मीर्वृद्धिप्रदा गृहे शैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रां श्रीमतीं धर्मे गतिं शुभां श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये 12 ओं नमश्चण्डिकायै ओं क्लीं ऋषिर्वाच एतत्ते कथितं भूपदेवी माहात्म्यमुत्तमम् एवं प्रभावासा देवी येदं धार्यते जगतो विद्या तथैव क्रियते भगवद्विष्णुमाजया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहदास्य मोहमेष्यन्ति चापरे तामुपैः महाराज शरणं परमेश्वरीम् आराधता सेवनृणां भोगस्वर्गापवर्गदा मार्कण्डेयो वाच इति तस्य वच श्रुत्वा सुरथः स्रडाधिपः रणपत्य महाभागं तं वशं शंसितव्रतं निर्विण्णोति ममत्वेन राज्यापहरणेन च जगाम सद्यः तपसे शचवैश्यो महामुने सन्दर्शनार्थं मम्बाया नदी पूर्णमास्थितः स च वैश्यस्तपस्तेऽपि देवी सूक्तं परञ्जपन् तौ तस्मिन् पुल्ने देव्याः कृत्वा मूर्तिं महिमयीम् अर्हणाञ्चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारो यथाहारो तन्मनस्कौ समाहितौ ततस्तु बलिञ्चेऽब्नजगात्र सुरक्षितम् एवं समाराधयितो स्त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राहचण्डिका देव्यवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि ततो मार्कण्डेयो उवाच ततो वव्रे नृपो राज्यमविभ्रं शन्यजन्मनि अत्रैव जनजं राज्यं हतशत्रुबलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्छितकारकं देव्यवाच स्वल्पैर्होभिन्नृपते स्मराज्यं प्राप्स्यते भवान् अत्वा रिपो न स्खलितं तव तत्र भविष्यति मृतश्च भुजः सम्प्राप्य जन्मदेवाद्व्यवस्वतः सावर्णिको मनुर्नाम भवान् भुवि भविष्यति वैश्यवर्यत्वयाजश्च पुरोस्मृतोऽभिवाञ्छितः तं प्रगच्छामि संसिद्ध्ये तव ज्ञानं भविष्यति मार्कण्डेयो वाच इति तत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभीष्टुता एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्मसमासाद्य सावर्णिर्भविता मनुः एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्मसमासाद्य सावर्णिर्भविता मनुः क्लीं ओं श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये 13